श्री गुरुभ्यो नमः। दहराधिकरणम्। अत्र छान्दोग्ये अष्टमाध्याये विद्यमानं वाक्यम् आरम्भवाक्यं विषयः। अथ यदिदमस्मिन् ब्रह्मपुरे दहरे दहरं पुण्डरीकं वेश्म दहरोऽस्मिन् अन्तराकाशः तस्मिन् यदन्तस्तदन्वेष्टव्यं तद्वाव विजिज्ञासितव्यम् इत्यादि वाक्यं समाम्नायते। अथ यदिदम् अस्मिन् ब्रह्मपुरे दहरं पुण्डरीकं वेश्म दहरोऽस्मिन् अन्तराकाशः इत्यस्ति। दहरोऽस्मिन् अन्तराकाशः इत्यत्र दहराकाशः इति अयमेव पदार्थः उच्यते। दहराकाशः इति दहराकाशशब्देन आकाशः नोच्यते किन्तु परमात्मा एव उच्यते इति निर्णयितुम् अधिकरणम् आरभ्यते। वाक्यस्य योजना सामान्यतः उच्यते अथ यदिदम् अस्मिन् ब्रह्मपुरे। सिद्धान्तिनाम् अभिमता योजना वर्तते। ब्रह्मपुरम् इत्यनेन शरीरं स्वीकृतं, तत्र दहरं पुण्डरीकं वेश्म वर्तते। वेश्म इत्युक्ते गृहम् इत्यर्थः। दहरम् इत्यस्य अल्पम् इत्यर्थः। पुण्डरीकम् इति पुण्डरीकसदृशं। वेश्म हृदयं हृत्पुण्डरीकम् इति विवक्षितं। हृदयं विवक्षितमस्ति। तत्र तस्मिन् हृदये वेश्म इत्युक्ते अवकाशः इति वा? वेश्म इति गृहमित्येव भवनमित्येव अर्थः। स्वल्पं किञ्चित् एवम् एतद् वर्तते। तत्र दहरं पुण्डरीकं वेश्म दहरः अस्मिन् अन्तराकाशः। अस्मिन् हृदये दहरः अन्तराकाशः वर्तते। वेश्मनि अस्मिन् वेश्मनि दहरः अल्पः अन्तराकाशः वर्तते। दहरोऽस्मिन् अन्तराकाशः तस्मिन् यदन्तस्तदन्वेष्टव्यं तद्वाव विजिज्ञासितव्यं। तस्मिन् हृदये तस्मिन् इत्यनेन दहराकाशे इति न, हृदये इति स्वीक्रियते सिद्धान्तिना। तच्च विचारणीयं। सिद्धान्तरीत्या अस्मिन् तस्मिन् इत्यनेन पूर्वपरामृष्टे वेश्मनि पुण्डरीकं वेश्म तस्मिन् यदन्तः अन्तः किमस्ति? दहराकाशः अस्ति। तदन्वेष्टव्यं तद्वाव विजिज्ञासितव्यम् इति। अन्वेष्टव्यत्वं विजिज्ञासितव्यत्वं च परमात्मनः लिङ्गम् इति कृत्वा परमात्मैव अत्र दहराकाशशब्देन उच्यते। दहराकाशः इति साक्षात् दहराकाशः इति पदं नास्ति, परन्तु दहरः अन्तराकाशः इति पदद्वयप्रयोगः अस्ति। तदर्थं तस्य निर्णयाय इदानीं विचारः आरम्भणीयः। तत्र इत्यादि वाक्यं समाम्नायते। तत्र योऽयं दहरे हृदये पुण्डरीके दहरः आकाशः श्रुतः सः किं भूताकाशः अथवा विज्ञानात्मा अथवा परमात्मा इति संशय्यते। दहराकाशः भूताकाशो वा जीवात्मा वा परमात्मा वा? कुतः संशयः? आकाशब्रह्मपुरशब्दाभ्यां संशयः। आकाशपदं वर्तते। आकाशशब्दो हि अयम् आकाशशब्दो हि अयं भूताकाशः परस्मिंश्च प्रयुज्यमानः दृश्यते। भूताकाशे परस्मिंश्च प्रयुज्यमानो दृश्यते। आकाशशब्दः उभयसाधारणः प्रयुज्यमानो दृश्यते। भूताकाशे परमात्मनि च। एवं तत्र किं भूताकाशे एव दहरः स्यात् किं वा परमात्मा इति संशयः आदौ। एवं अतः भूताकाशो वा परमात्मा वा इति तद्वशात् संशयः। तथा ब्रह्मपुरमिति किं जीवोऽत्र ब्रह्मनामा तस्य इदं पुरं शरीरं ब्रह्मपुरम् अथवा परस्यैव ब्रह्मणः पुरं ब्रह्मपुरम् इति। तत्र ब्रह्मशब्देन जीवः स्वीक्रियते वा परमात्मा स्वीक्रियते वा? ब्रह्मपुरम् इति अस्ति किल। ब्रह्मपुरम् इत्युक्ते शरीरं विवक्षितं।
ब्रह्मपुरम् इत्यनेन शरीरं विवक्षितं शरीरे ब्रह्मणः अभिव्यक्तिरस्ति जीवस्याप्यस्ति एवं परन्तु शरीरे अभिव्यज्यते चेत् तद् जीवः एव खलु ब्रह्म अत एव ब्रह्मशब्दः उभयत्र प्रयोक्तुं शक्यः यद्यपि श्रुतौ परमात्मनि प्रसिद्धप्रयोगः तद् आकाशशब्दस्यापि तथैव आकाशशब्दस्य भूताकाशे रूढिः श्रुतौ उभयत्र प्रयोगः ब्रह्मशब्दस्यापि उभयत्र प्रयोगः अस्ति इदं ब्रह्म आयाति इत्यादि वाक्यं वर्तते जीवपरं ब्रह्मपदं तत्र उपनिषत्सु वर्तते एवञ्च अत्र ब्रह्मणः पुरं ब्रह्मपुरम् इति विग्रहो वक्तव्यः ब्रह्मशब्देन परमात्मनः ग्रहणे परमात्मनस्तु सर्वसम्बन्धित्वात् शरीरेण विशिष्य कोऽपि सम्बन्धो नास्ति अतः सम्बन्धविशेषः यदा परिकल्पनीयः तदा स्वस्वामिभावसम्बन्धस्य स्फुरणात् जीवात्मा एव अत्र ब्रह्मशब्देन ग्राह्यः इति भाति यतोहि तस्य इदं तत्स्वामिकं पुरं भवति शरीरं ब्रह्मणस्तु अत्रैव स्थितिः इति न सर्वसम्बद्धत्वात् इदमपि भवति तावदेव जीवात्मनस्तु इदं शरीरम् इति यदस्ति तत् साक्षात् तत्स्वामिकं वर्तते इति कृत्वा सः ग्रहीतव्यः इत्यपि भाति इति इदानीम् अधिष्ठानत्वे सत्यपि स्वामित्वं घटते अधिष्ठानस्यापि स्वामित्वं वक्तुं शक्यते स्वामित्वं नाम कीदृशं स्वामित्वं तन्नियम्यत्वमस्ति एवं नियामकत्वमस्ति तन्नियामकत्वं ब्रह्मणो वर्तते तत् सर्वनियामकत्वमस्ति अस्यैव विशिष्य नियामकमिति न जीवस्य तु स्वकीयकर्मफलेन आर्जितं शरीरं वर्तते अतः तस्यैव तद् तस्य तेनैव विशिष्य सम्बन्धो वर्तते तावदेव तत्र स्वस्वामिभावसम्बन्धः इति परमात्मानमादाय स्वस्वामिभावसम्बन्धः इति न वक्तव्यं नियम्यनियामकभावः इति अन्यत् अतः यतः स्वत्वं स्वामित्वम् इत्येतत् सर्वं कानिचन नियामकानि अपेक्ष्य वक्तव्यानि भवन्ति केवलं नियम्यनियामकभावः इति तावन्मात्रेण तथा नोच्यते राजा राज्यस्य नियामको भवति परन्तु राज्यं राज्ञः स्वं नास्ति यथेष्टविनियोगित्वं नास्त्येव तत्र जीवस्य परस्य वा अन्यतरस्य पुरस्वामिनः दहराकाशत्वे संशयः तथा ब्रह्मपुरमिति किं जीवोऽत्र ब्रह्म नाम तस्य इदं पुरं शरीरं ब्रह्मपुरम् अथवा परस्यैव ब्रह्मणः पुरं ब्रह्मपुरम् इति विकल्पः अथवा ब्रह्मशब्देन परमात्मा एव ग्राह्यः तर्हि अभिव्यक्तिम् अभिप्रेत्य प्रसिद्धा रीतिरस्ति खलु अतः ब्रह्मपुरं शरीरम् अभिव्यक्तिस्थानम् इत्यर्थे सिद्धान्तिना योजयितुं शक्यते तत्र जीवस्य परस्य वा अन्यतरस्य पुरस्वामिनः दहराकाशत्वे संशयः जीवस्य वा परस्य वा अन्यतरस्य इदानीं प्रथमतः जीवो वा परमात्मा वा इति पश्यामः जीवस्य वा परस्य वा अन्यतरस्य पुरस्वामिनः इति उक्तं तर्हि उभयत्रापि स्वामित्वमस्ति परेपि स्वामित्वं तत् मुख्यं न भवति इति कथञ्चित् व्यवहारे क्लेशो नास्ति इदानीम् अयं राजा अस्य राज्यस्य स्वामी इति लोके व्यवहारो भवति तत् कयाचिदपेक्षया न भवति इति न मुख्यं न तत् अन्यतरस्य पुरस्वामिनः दहराकाशत्वे संशयः तत्र नाम दहराकाशशब्देन अनयोर्मध्ये कः प्रतिपाद्यते इति संशयः एवं यदि ब्रह्मशब्देन परमात्मा उच्यते तर्हि ब्रह्मपुरे इत्युक्ते परमात्मपुरे इत्यर्थो लभ्यते तत्र कः स एव परमात्मा एव यदि परमात्मपुरम् इति यदा विवक्षा क्रियते तर्हि तत्र केन स्थातव्यं परमात्मना स्थातव्यं परमात्मविवक्षायां खलु परमात्मपुरम् इति वक्तव्यं जीवस्य विवक्षायां जीवपुरम् इति वक्तव्यं व्यवहाररीतिः तथा एव तथा च ब्रह्मशब्देन जीवस्य ग्रहणे ब्रह्मपुरम् इति शरीरम् उक्तं भवति तत्र कः स्वामी जीव एव ब्रह्मशब्देन परमात्मनः ग्रहणे ब्रह्मपुरम् इति शरीरमेव उक्तं भवति तत्र कः स्वामी इत्युक्ते परमात्मा इति विवक्षाभेदेन तर्हि कस्य दहराकाशत्वं वक्तव्यम् इति दहराकाशत्वं दहराकाशशब्देन प्रतिपाद्यमानत्वं कस्य वक्तव्यं
तत्र आकाशशब्दस्य भूताकाशे रूढत्वात् भूताकाश एव दहरशब्दः इति प्राप्तं भूताकाशे एव दहरशब्दः इति प्राप्तं न नास्ति न न भूताकाश एव दहरशब्दः ओ दहरशब्दप्रतिपाद्यः इत्यर्थः आकाशशब्दः परमात्मा इति उच्यते खलु तद्वत् भूताकाशे इत्यपि शक्यते तत्परतया भूताकाशकोटिः प्रथमतः तस्य च दहरायतनापेक्षया दहरत्वं दहरम् आयतनम् अपेक्षया तस्य दहरत्वं कथम् इति शङ्का भवति अत्र भूताकाशस्य परिग्रहो न घटते कुतः तस्य व्यापित्वेन दहरत्वाभावात् अल्पत्वाभावात् इत्यस्य उत्तरं किम् यावान् वा अयम् आकाशस्तावानेषु न न न तस्य च दहरायतनापेक्षया दहरत्वम् इत्युक्ते तत् समाधानं तत् तस्य भूताकाशस्य दहरत्वं कथम् इत्युक्ते दहरम् आयतनम् अपेक्ष्य एवं दहरम् अल्पम् आयतनम् अल्पं स्थानम् अपेक्ष्य दहरत्वं हृदयपुण्डरीकं सिद्धान्तिनापि तथैव खलु वक्तव्यं जीवस्य वा परमात्मनो वा दहरत्वं कथम् इत्युक्ते दहरम् आयतनम् अपेक्षया आयतनं नाम अभिव्यक्तिस्थानम् इत्यर्थः तद्दहरमस्ति इति कृत्वा दहरत्वव्यवहारः यावान् वा अयम् आकाशस्तावानेषु अन्तर्हृदय आकाशः इति च बाह्याभ्यन्तरभावकृतभेदस्य उपमानोपमेयभावः द्यावा पृथिव्यादि च तस्मिन् अन्तः भूताकाशपक्षे अन्यः क्लेशो भवति कः क्लेशः अग्रे एकं वाक्यम् अत्र विषयवाक्यं पश्य विषयवाक्ये तन्नोक्तं वा विषयवाक्ये नोक्तम् अग्रे अस्ति यावान् वा अयम् आकाशः यावान् वा अयम् आकाशः तावान् अन्तर्हृदये आकाशः यावान् वा अयम् आकाशः इत्यनेन बाह्यः आकाशः प्रदर्श्यते अयं बाह्यः आकाशः यावान् वर्तते तावान् अयम् अन्तर्हृदये दहराकाशः वर्तते इत्युक्ते प्रसिद्धेन आकाशेन भूताकाशेन सह उपमा क्रियमाणा अस्ति तर्हि उपमानोपमेयभावो वक्तव्यः उपमानोपमेयभावश्च भेदं विना न घटते अन्तः विद्यमानः आकाशोऽपि भूताकाशश्चेत् भूताकाशेन उच्यमानं सादृश्यं कथं योजयितुं शक्यते भेदे सत्येव योजयितुं भेदे सत्येव योजयितुं शक्यते शेनेन अभिचरन् यजेत यथा ह्ययं निपत्य आदत्ते शेनो यथा ह्ययं शेनो निपत्य आदत्ते अत्र तथा अयं भ्रातृव्यं निपत्य आदत्ते इत्युक्ते अयम् इत्यनेन यागः उच्यते चेत् शेनपक्षिणा सह तस्य सादृश्यं वर्णयितुं शक्यते यदि शेनपक्षी एव अत्र विधीयते तर्हि शेनपक्षिणा सह शेनपक्षिणः एव उपमानं कर्तुं न शक्यते इतिवत् शङ्का क्रियते शङ्कायां सत्यां तत्र उत्तरम् औपाधिकभेदं प्रकल्प्य उपमानोपमेयभावः योजनीयः इति पूर्वपक्षिणां समाधानं यावान् वा अयम् आकाशस्तावानेषः अन्तर्हृदय आकाशः अन्तर्हृदये आकाशः इति च बाह्याभ्यन्तरभावकृतभेदस्य उपमानोपमेयभावः बाह्याभ्यन्तरभावकृतभेदस्य आकाशस्य एकस्यैव आकाशस्य बाह्यत्व आभ्यन्तरत्वाभ्याम् औपाधिकभेदं प्रकल्प्य उपमानोपमेयभावः योजनीयः द्यावा पृथिव्यादि च तस्मिन् अन्तः समाहितम् आकाशात्मना आकाशस्य एकत्वात् द्यावा पृथिव्यादिकम् अस्मिन् समाहितम् इत्यपि अग्रे उक्तिरस्ति द्यावा पृथिव्यादिकम् अस्मिन् कथं दहरे अस्मिन् आकाशे स्थातुं शक्नोति इति चेत् सत्यं अस्य तु बाह्यभूताकाशेन वास्तविकम् ऐक्यमस्ति खलु तदभिप्रेत्य वास्तविकम् ऐक्यम् आदाय द्यावा पृथिव्यादि च तस्मिन् अन्तः समाहितम् इत्युक्ते स्थापितं स्थितम् इत्यर्थः प्रतिष्ठितम् इति अवकाशप्रदातृत्वात् सर्वम् आकाशे प्रतिष्ठितं बाह्ये आकाशे महाकाशे
अयं च दहराकाशः भूताकाशे एव खलु एवं तर्हि भूताकाशस्य दहरत्वकृत दहरपुण्डरीकायतनत्वकृत औपाधिकभेदप्रकल्पनेऽपि वस्तुतः महाकाशेन ऐक्यं वर्तते एतदादाय महाकाशे सर्वं प्रतिष्ठितं चेत् अत्रापि प्रतिष्ठितम् इति योजयितुं शक्यते अवकाशात्मना आकाशस्य एकत्वात् सर्वस्य अवकाशप्रदातृ एतत् महाकाशः महाकाशं यदस्ति तेन एकत्वात् द्यावा पृथिव्याति समाहितम् इत्यपि योजयितुं शक्यते इति आकाशपूर्वपक्षः जातः एवं भूताकाशो वा स्यादिति पूर्वपक्षः योजितः अथवा अस्मिन् पक्षे आकाशस्य उपासना क्रियते वा किम् आम् आकाशस्यैव उपास्यत्वं भवति अधिष्ठार्थम् इत्येव खलु भवतु अथवा जीवो दहरः इति प्राप्तं ब्रह्मपुरशब्दात् इदानीं ब्रह्मपुरम् इति शब्दस्य स्वारस्यम् आदाय जीवकोटिः उत्थाप्यते पूर्वोक्तरीत्या एव ब्रह्मपुरम् ब्रह्मशब्दः यद्यपि प्रसिद्धतरः परमात्मनि तथापि जीवे योजयितुं शक्यते ब्रह्मपुरम् इति तु शरीरं विवक्षितम् इत्यत्र सन्देहो नास्ति शरीरस्य ब्रह्मपुरत्वम् इत्युक्ते तत्र ब्रह्मशब्देन जीवः ग्राह्यः इति भाति तस्य खलु तत् कर्मार्जितं भोगायतनं वर्तते जीवस्य हि इदं पुरं सत् शरीरं ब्रह्मपुरम् इत्युच्यते तस्य स्वकर्मणा उपार्जितत्वात् भक्त्या च तस्य ब्रह्मशब्दवाच्यत्वं जीवस्य गौण्या भक्त्या इत्युक्ते गौण्या ब्रह्मशब्दवाच्यत्वं न हि परस्य ब्रह्मणः शरीरेण स्वस्वामिभावः सम्बन्धोऽस्ति तत्र पुरस्वामिनः पुरैकदेशे अवस्थानं दृष्टं यथा राज्ञः एवं न हि परस्य ब्रह्मणः शरीरेण स्वस्वामिभावसम्बन्धो नास्ति इत्येव उक्तम् एवं तर्हि पुरस्वामिनः पुरैकदेशे अवस्थानं कथं सङ्गच्छते इति पृष्टे दृष्टान्तेन समाधानम् आम् तत्र पुरस्वामिनः पुरैकदेशे अवस्थानं पुरस्वामी चेत् पुरस्य एकदेशे सः वर्तते इति वक्तव्यं पुरस्वामिनः पुरैकदेशे अवस्थानं दृष्टं यथा राज्ञः राजा पुरस्वामी पुरस्य एकदेशे सः तिष्ठति अत्र शङ्का कथमानेतव्या किं का शङ्का पुरस्वामी अपि पुरैकदेशे तिष्ठति वा इति न तत्र जीवपक्षे सम्यक् योजयितुं शक्यते इति लिखति तावदेव जीवपक्षे पुरैकदेशे अवस्थानं सम्यक् योजयितुं शक्यते पुरस्वामी अत्र पुरस्वामिना खलु तत्र भवितव्यं तत्र पुरस्वामी तत्र तिष्ठति इति वक्तुमेव ब्रह्मपुरम् इति कीर्तनं कृतं शरीरस्य शरीरम् इति वक्तव्ये ब्रह्मपुरम् इति किमर्थम् इत्युक्तं सः तत्र स्वामी तिष्ठति पुरस्वामी पुरस्वामिनः कृते खलु स्थितिः वक्तव्यं तद् पुरम् इति वक्तव्यं मन उपाधिकश्च जीवः मनश्च प्रायेण हृदये प्रतिष्ठितम् इत्यतः जीवस्यैव इदं हृदये अन्तरवस्थानं स्यात् अतः जीवः तत्र अन्तरवस्थितः इति वक्तुं शक्यं मनश्च प्रायेण हृदये प्रतिष्ठितं प्रायेण इत्युक्ते अन्यत्र गमने यदा किञ्चित् निमित्तं नास्ति तदा हृदये तिष्ठति इति दहरत्वमपि तस्यैव आराग्रूपमितत्वाद् अवकल्पते आराग्रमात्रः इति जीवस्य वर्णनं क्रियते स्वयमेव उपाधिकृतपरिच्छेदः तस्य अस्ति आकाशोपमितत्वादि च ब्रह्माभेदविवक्षया भविष्यति दहरत्वम् उपाधिवशात् वर्तते एव जीवस्य तर्हि आकाशोपमितत्वं कथं यावान् वा अयम् आकाशः तावान् अन्तर्हृदये आकाशः इत्यस्ति इदानीं दहराकाशशब्देन जीवः गृह्यते स तु परिच्छिन्नः इति भवता अङ्गीकृतं तर्हि यावान् वा अयं व्यापकः आकाशः तावान् अयं वर्तते इत्युक्ते विभुत्वं ज्ञायते सर्वव्यापित्वं ज्ञायते तत् कथं जीवस्य सङ्गच्छते इत्युक्ते परमात्माभेदविवक्षया वस्तुतः परमात्मना सह अभेदो वर्तते इति कृत्वा वस्तुतो विभुत्वम् आदाय सः व्यवहारः उपाधिकृतं परिच्छिन्नत्वम् आदाय दहरत्वव्यवहारः द्वयमपि सङ्गच्छते न चात्र दहरस्य आकाशस्य अन्वेष्टव्यत्वं विजिज्ञासितव्यत्वं च श्रूयते किञ्च इति युक्त्यन्तरं वस्तुगत्या अत्र इत्युक्ते इयं शङ्का भवति
दहराकाशः जीवः इति यदि उच्यते भूताकाश इति वा उच्यते तदा तद्वाव विजिज्ञासितव्यं तद् अन्वेष्टव्यं विजिज्ञासितव्यम् इत्यादि वाक्यशेषः कथं योजनीयः इति यतः सः अन्विष्टः अन्विष्टो वर्तते तस्य तु इदानीं जीवः अहमिति प्रतीयते अहमिति प्रतीयमानः इति कृत्वा तस्य प्रागेव अन्विष्टत्वात् संसारदशायामेव ज्ञायमानत्वात् लिङ्गादिना शरीरातिरिक्तत्वस्यापि अवगन्तुं शक्यत्वात् तत्र अन्वेष्टव्यत्वं नास्ति विजिज्ञासितव्यत्वं नास्ति इत्युच्यमाने सत्यम् अत एव तत्र समाधानं दीयते न चात्र दहरस्य आकाशस्य अन्वेष्टव्यत्वं विजिज्ञासितव्यत्वं वा श्रूयते अत्र विषयवाक्यं सम्यक् पश्यतु इति वदति दहराकाशः जीवः भवतु दहराकाशस्य अत्र अन्वेष्टव्यत्वं नोच्यते तस्मिन् यदन्तस्तदन्वेष्टव्यमिति खलु उच्यते इति एवञ्च तच्छब्देन दहराकाशः स्वीकृतः दहराकाशः जीव एव सः न अन्विष्यताम् अन्विष्टः एव अस्ति तस्मिन् यदन्तः सः परमात्मा भवतु एवञ्च तच्छब्देन दहराकाशं गृहीत्वा तस्मिन् यदन्तः कः परमात्मा तस्य अन्वेष्टव्यत्वम् उच्यते वाक्यं सम्यक् अस्ति योजयितुं शक्यते एवञ्च दहराकाशस्यैव परमात्मत्वं वक्तव्यमिति किमर्थं दुराग्रहः इति पूर्वपक्षिणां शब्देन सन्निकृष्टः अर्थः दहराकाशः एव अस्ति स एव साक्षात् ग्रहीतुं शक्यते हृदयं व्यवहितं तदेव गृहीत्वा अत्र वाक्ययोजनसम्भवे किमर्थं दहराकाशस्य परमात्मत्वं वक्तव्यमिति नापेक्षते अतः दहराकाशः भूताकाशो वा भवतु जीवो वा भवतु तस्मिन् यदस् अन्तः इति परविशेषणत्वेन उपादानात् तस्मिन् यदन्तः इति परविशेषणत्वेन उपादानात् तस्मिन् यदन्तः इति परविशेषणं परमात्मनः विशेषणम् इति नाम तत्र तच्छब्दः परमात्मविशेषणम् अतः तत्र परब्रह्म भवतु तस्मिन् यदन्तः सः परमात्मा भवतु इति अतः उत्तरं ब्रूमः परमेश्वर एवात्र दहराकाशः भवितुमर्हति न भूताकाशः जीवो वा कस्मात् उत्तरेभ्यः वाक्यशेषगतेभ्यः हेतुभ्यः वाक्यशेषे यदा पश्यामः वाक्यशेषं पश्यामश्चेत् तत्र दहराकाशस्यैव परमात्मत्वे अनेकानि लिङ्गानि दृश्यन्ते तस्मादेव तन्न उपेक्षितुं शक्यं दहराकाशस्यैव परमात्मत्वे लिङ्गानि प्रतिपाद्यः एव परमात्मा इति न केवलं तच्छब्दप्रतिपाद्यः एवं पूर्वपक्षिणा तथा उक्तं तच्छब्दप्रतिपादित्वं परमात्मनः तच्छब्दप्रतिपादित्वमिति न विजिज्ञासितव्यम् अन्वेष्टव्यम् इत्यनेन परमात्मा उच्यते तच्छब्देन दहराकाशः परामृश्यते दहराकाशे यद् अन्तः दहराकाशस्य अन्तः परमात्मा इत्युक्तम् इदानीं सिद्धान्ते तथा न वक्तुमिच्छति दहराकाश एव परमात्मा दहराकाशशब्देन अत्र उच्यमानः परमात्मा वर्तते इति विशेषः सः साधनीयः उत्तरेभ्यो वाक्यशेषगतेभ्यो हेतुभ्यः तथा हि अन्वेष्टव्यतया विहितस्य दहरस्य आकाशस्य तं चेद् ब्रूयुः इत्युपक्रम्य किं तदत्र विद्यते यदन्वेष्टव्यं यद्वाव विजिज्ञासितव्यम् इत्येवम् आक्षेपपूर्वकं प्रतिसमाधानवचनं भवति तदेव अन्वेष्टव्यतया अन्ततो गत्वा वक्ष्यमाणरीत्या अन्वेष्टव्यतया विहितः दहराकाश एव अन्वेष्टव्यतया विहितस्य दहराकाशस्य तं चेद् ब्रूयुः इत्युपक्रम्य किं तदत्र विद्यते यदन्वेष्टव्यं यद्वाव विजिज्ञासितव्यम् इत्येवम् आक्षेपपूर्वकं प्रतिसमाधानवचनं भवति वाक्यशेषे किं स ब्रूयात् यावान् वा अयम् आकाशः तावानेषु अन्तर्हृदय आकाशः उभे अस्मिन् द्यावा पृथिवी अन्तरेव समाहिते इत्यादि स ब्रूयात् किं ब्रूयात् सः उत्तरवादी उत्तरवक्ता ब्रूयात् यावान् वा अयम् आकाशस्तावान् एषु अन्तर्हृदये आकाशः इति वक्तव्यं यावान् वा अयं बाह्यः आकाशः तावान् अत्र अन्तर्हृदये आकाशः अस्ति
उभे अस्मिन् द्यावा पृथिवी उभे अपि अन्तरेव समाहिते इत्यादि वक्तव्यम् इत्युक्तम्। तत्र पुण्डरीकदहरत्वेन प्राप्तदहरत्वस्य आकाशस्य प्रसिद्धाकाश उपम्येन दहरत्वं निर्वर्तयन् भूताकाशत्वं दहराकाशस्य निवर्तयति इति गम्यते। प्रथमतः भूताकाशपक्षस्य परित्यागे दहरस्य आकाशस्य निर्वर्तयति। दहरस्य आकाशस्य इत्यस्ति। दहरस्य आकाशस्य इत्येव अस्ति। तर्हि नाम इदानीं दहराकाशशब्देन दहरावच्छिन्नः आकाशः उच्यते खलु? नोच्यते। दहरः इत्युक्ते अल्पः इत्यर्थः। दहरो नाम हृदयम् इत्यर्थो न। दहरशब्दस्य अल्पः इत्यर्थः। अल्पः आकाशः, अल्पपरिमाणकः आकाशः इत्येव अर्थः, वाच्यार्थः स एव। सः भूताकाशो न इत्यत्र इदानीं हेतुः लब्धः। कथं भवति? पूर्वोक्तरीत्या अयम् आकाशः, बाह्यः यः आकाशः सः यावान् तावान् अत्र अन्तर्हृदये आकाशः इत्युच्यते। उपमानोपमेयभावेन वर्णनं क्रियते। तर्हि बाह्यस्य आकाशस्य बाह्यः आकाशः यावान् वर्तते तावान् अयम् अन्तः वर्तते इत्युक्ते किमर्थं तथा उक्तम् इत्युक्ते पुण्डरीकदहरत्वेन प्राप्तदहरत्वस्य आकाशस्य पुण्डरीकस्य दहरत्वं वर्तते, अल्पत्वं वर्तते, अल्पपरिमाणत्वं वर्तते। तदधिष्ठितत्वात् अस्यापि प्राप्तं दहरत्वं। तच्च दहरत्वं निवर्तनीयं। स्वभावतः प्राप्तं दहरत्वं तन्निवर्तनीयम् इति कृत्वा प्रसिद्ध आकाश औपम्यं क्रियते श्रुत्या। उपाधिना प्राप्तं दहरत्वं निवर्तयितुं हृदये वर्तते इति कृत्वा हृदयस्य दहरत्वात् अयमपि दहरः इति प्राप्तं। तं प्राप्तं दहरत्वं वारयितुं विभुना आकाशेन सह साम्यमुच्यते। यावान् वा अयम् आकाशः इति। यद्यप्याकाशशब्दः भूताकाशे रूढः तथापि तेनैव तस्य उपमा नोपपद्यते इति भूताकाशशङ्का निवर्तिता भवति। तेनैव तस्य उपमा न शक्यते पूर्वोक्तरीत्या, अतः भूताकाशशङ्का निवर्तिता भवति। नन्वेकस्याप्याकाशस्य बाह्याभ्यन्तरकल्पितत्वेन भेदेन उपमानोपमे भावः सम्भवति इत्युक्तं। तदपि उक्तं किल पूर्वपक्षिणा। बाह्यत्वम् औपाधिकं भेदमादाय एकस्यैव भेदं प्रकल्प्य सादृश्यवर्णनं सम्भवति किल। नैवं सम्भवति। अगतिका हि इयं गतिः यत् काल्पनिकभेदाश्रयणं। काल्पनिकभेदमाश्रित्य उपमानोपमेयभाववर्णनम् इति तु अगतिका गतिः, तस्याः अत्र अपेक्षा नास्ति। अपि च कल्पयित्वापि भेदम् उपमानोपमेयभावं वर्णयतः परिच्छिन्नत्वादाभ्यन्तरस्य आकाशस्य न बाह्याकाशपरिमाणत्वम् उपपद्येत। अपि च इदानीं भवता आभ्यन्तरत्वमादाय कश्चित् आकाशः बाह्यत्वेन अन्यः आकाशः कल्पितः। तत्र बाह्यत्वेन प्रसिद्धः आकाशः सर्वव्यापकः। तेन सह यदा उपमानं क्रियते तर्हि परिच्छेदं वारयति उपमानकरणेन इत्युक्तं। परिच्छेदो वारितश्चेत् उपाधिर्नष्टः। एवं खलु। इदानीं भेदः कल्पनीयश्चेत् बाह्यत्वम् आभ्यन्तरत्वं च परिपालनीयम्। आभ्यन्तरत्वेन रूपेण कश्चित् अन्तः परिकल्पितः आकाशः कदा बाह्यापेक्षया भिन्नः इति चिन्तयितुं शक्यते। तम् उपाधिमादाय पश्यामश्चेदेव तदुपाधिमादाय तस्य परिच्छिन्नपरिमाणवत्वं प्रकल्प्य अयम् आन्तरः इति वक्तव्यं। यदा उपमानं क्रियते तदा सः परिच्छेदः नष्टो भवति, तर्हि भेदोपि नष्टो भवति। भेदकल्पनं नष्टं। भेदकल्पनं कृत्वा उपमानोपमेयभावः, उपमानोपमेयभावे अङ्गीकृते भेदनाशः इत्येवं स्यात्। आचार्यः तत्र उपमालङ्कारः एव उपमालङ्कारः एव स्वीकर्तव्यः इति किं नियामकम्? उपमालङ्कारस्य अत्र अवयवाः दृश्यन्ते।
उपमालङ्कारः प्रतीयते न अनन्यालङ्कारोऽपि भवितुं शक्यते खलु न शक्यते इति तत्रापि अनन्वयालङ्कारपक्षः अपि अगतिकागतिरेव अनन्वयालङ्कारो न अनन्यालङ्कारः अनन्वय इत्येव वक्तव्यम् अनन्वयो गगनं गगनाकारं तदेव अनन्वयालङ्कारः एव अनन्वयालङ्कारः वक्तव्यश्चेदपि इदं तत्रापि चिन्तितं कुत्र यथा वै श्येनो निपत्यादत्ते एवमयं भ्रातव्यं निपत्यादत्ते इति तत्रापि अनन्वयालङ्कारपक्षे गौरवम् अनेकत्र लक्षणा कर्तव्या वाक्यलक्षणा स्वीकर्तव्या इत्यादि समाहितं यतोहि अनन्वयालङ्कारेण किं तात्पर्यं पर्यवस्यति रामरावणयोर्युद्धम् अनन्याचरितं गगनं निरुपमत्वे पर्यवसानं भवति एवञ्च गगनं कथमित्युक्ते गगनं गगनाकारम् इति कथयतः कः आशयः गगनं यदि अन्येन उपमीयेत इति यदि गगनसदृशम् अन्यत् स्यात् नास्ति खलु अन्यत् तस्मात् गगनं गगनेनैव उपमीयते इत्यस्य अर्थः कः गगनस्य उपमानं नास्ति इत्यर्थः एवञ्च गगनम् उपमानरहितम् इत्येवं वाक्यार्थे पर्यवसानं कर्तव्यम् इति कृत्वा लक्षणा आश्रयणीया वर्तते तादृश अर्थे पर्यवसानाय लक्षणा आश्रयणीया उपमालङ्कारस्तु स्वरसः यः प्रतीयते तत्र कापि लक्षणा नास्ति चन्द्रसदृशं मुखम् इत्युक्ते कुत्रापि लक्षणा नास्ति कुत्रापि लक्षणा नास्ति तत्र अयम् आकाशः यावान् तावान् अयम् आकाशः इत्युक्ते लाक्षणिकार्थः नापेक्ष्यते इदं तर्हि लाक्षणिकार्थः स्वीकर्तव्यः इति कृत्वा कुत्रापि अनन्वयालङ्कारः मास्तु इत्युक्ते अनन्वयालङ्कारलोपप्रसङ्गः इति न वक्तव्यं वस्तुगत्या अलङ्कारशब्दः एव अत्र न वक्तव्यः अनन्वयः उपमा इति उच्यताम् उपमा अलङ्कारः इति न अनन्वय अलङ्कारः इति वा उपमा अलङ्कारः इति वा अलङ्कारशब्दो न वक्तव्यः यतः इदम् अलङ्करणाय नोक्तं किञ्चित् सहृदय रञ्जनाय नोक्तम् अलङ्करणाय नोच्यते इदं वस्तुस्थितिं दर्शयितुम् उपमा प्रदर्श्यते इत्येव तत्र उपमया निर्वाहसम्भवे अन्यं नापेक्षते कविवाक्ये तु यत्र अनन्वयालङ्कारः विवक्षितः इति ज्ञायते तादृशस्थले तत्र लक्षणां स्वीकृत्य अर्थवर्णने दोषो नास्ति अतः अनन्वयत्वनिरूपणमपि अनावश्यकमेव अपि च कल्पयित्वापि भेदं उपमानोपमे भावं वर्णयतः परिच्छिन्नत्वादाभ्यन्तरस्य आकाशस्य न बाह्याकाशपरिमाणत्वम् उपपद्येत आभ्यन्तरत्वं परित्यज्य खलु यावान् वा अयम् उपमानोपमे भावः योजनीयः तद् योजिते च तस्मिन् उपाधिकृतपरिच्छिन्नत्वं नष्टं तर्हि भेदोऽपि नष्टः इति परन्तु इदानीं तत्र उपमानोपमे भावरूपः वाक्यार्थः इदानीं बोधितः तदनन्तरमेव भेदनाशः तेन प्रयोजनं नास्ति उपजीव्यविरोधो भवति किल उपजीव्यविरोधो भवति भेदं प्रकल्प्य वाक्यार्थबोधः जातः खलु न वाक्यार्थबोधः जातः इति न तथा न वक्तुं शक्यते उपमानोपमे भावश्च वक्तव्यः औपाधिकभेदं प्रकल्प्य इत्युक्ते औपाधिकभेदं किमर्थं प्रकल्पितः उपमानोपमे भावस्य वर्णनाय वर्णिते च उपमानोपमे भावे भेदो नष्टः इत्युक्ते भेदस्तु न नाशनीयः भेदं स्वीकृत्यैव उपमा यदि भेदो नश्यति विनश्यदवस्थं भेदमादाय सः वर्णयितुं न शक्यते उपमानोपमे भावः भेदं विना न घटते इति कृत्वा भेदः परिकल्पितः तर्हि सः भेदः उपमानोपमे भावनिर्वाहकः भवेत् उपमानोपमे भावप्रतीतिकालेपि सः भेदस्तिष्ठेत् इदानीं न तिष्ठति इति स्थिते एवं न वक्तव्यम् इति अतः वास्तविकं भेदमादाय एव अत्र योजनं कर्तुं शक्यते इति स्थिते तथैव कर्तव्यं तर्हि किं कर्तव्यम् इति चेत् दहराकाशशब्दस्य अर्थः आकाशः इति न किन्तु अन्यः कोऽपि तथा स्वीकारे यावान् वा अयम् आकाशः तावान् दहरः आकाशः इति वाक्यशेषः इति योजनं सम्भवति दहराकाशः परमात्मा इति स्वीकारे यावान् अयम् आकाशः बाह्याकाशः तावान् अयं
दहराकाशः परमात्मा वर्तते इति योजयितुं शक्यते। तर्हि उपमान उपमेयभाव प्रतीतिकालेपि भेदः वास्तविकः तत्र भवेत् इति किमर्थं तथा नियमः? प्रतीतिकाले वास्तविकः भवेत् इति नियमो नास्ति, काल्पनिकः अस्ति चेदपि पर्याप्तं। काल्पनिको वा अपेक्षते खलु? काल्पनिकोऽपि न स्यात् इदानीम् उपमान अत्र काल्पनिकोऽपि अयम् उपमानोपमेयभावः भवता अवगन्तव्यश्चेत् काल्पनिकोऽपि भेदः वारणीयः। यतः उपाधिकृतं परिच्छिन्नत्वं वारयितुमेव यावान् अयम् आकाशः तावान् इत्युक्तम्। अस्तु, नाम इदानीं प्रतीतिः जायते, ततः परं खलु भेदः नश्यति। न प्रतीतिकाले एव भेदो नश्यति, प्रतीतिरेव तर्हि न भवति इत्यर्थः। प्रतीतिरेव न उपपादयितुं शक्यते, प्रतीतिकाले एव भेदो नष्टः। तं भेदं नाशयन्ती एव एवं प्रतीतिर्जायते इत्युक्ते इदानीम् उपमानोपमेयभावो नास्ति इत्येव आगतम्। उपमानोपमेयभाववर्णनाय अपेक्षितभेदस्य परिपालनं कृत्वा इयं प्रतीतिः उपपादयितुं न शक्यते। इदानीं पूर्वपक्षिणा नाम प्रातिभासिककल्पनामादाय योजयितुं शक्यते उपमानोपमेयभावः। सत्यं। तर्हि सः बाध्यते। यथा अस्मन्मते व्यावहारिक औपाधिक तर्हि कयोः उपमानोपमेयभावः उक्तः? प्रातिभासिकयोः, नाम बाह्यत्वम् आभ्यन्तरत्वम् इति उपाधिद्वयम्। एवं इदं च काल्पनिकं नाम प्रातिभासिकम्। अस्तु भो, काल्पनिकमेव। कयोः उपमानोपमेयभावः उच्यते? आकाशयोरेव खलु? एवं। कल्पितभेदयोः आकाशयोः। एवं। कल्पितभेदयोः आकाशयोः उपमानोपमेयभावः उच्यते इत्युक्ते उपमानोपमेयभावः प्रतीतिकाले कल्पना नष्टा। अस्तु, प्रातिभासिकी सा कल्पना, तद् बाध्यते। तर्हि कदा कल्पितं? न वस्तुगत्या तयोः, वस्तुगत्या इत्युक्ते व्यवहारकाले तयोः अभेदः एव अस्ति, परन्तु प्रतिभासतः कञ्चन भेदं कल्पयित्वा श्रुतिः उपमानोपमेयभावं बोधयति इति वक्तुं शक्यते। यथा अस्मन्मते नाम भेदः अपि यदि प्रातिभासिकः तदा कल्पितः तर्हि न भवति उपमानोपमेयभावः, प्रतीतिर्न भवति। एवं प्रतीतिरेव न भवति भो तथा सति। तां कल्पितभेदं भञ्जयन्ती या प्रतीतिः सा अत्र उपमानोपमेयभावप्रतीतिर्वक्तव्या। सा अन्या काचन प्रतीतिश्चेत् चिन्ता नास्ति, इयमेव प्रतीतिः सा भञ्जिका वर्तते। पुनः आलोचयतु, तत्र विषयः स एव अस्ति। ननु परमेश्वरस्यापि ज्यायान् आकाशादिति श्रुत्यन्तरात् नैव आकाशपरिमाणत्वम् उपपद्यते। परमेश्वरः धराकाशः इति भवता उक्तं। तर्हि यावान् वा अयम् आकाशः तावान् अयं परमेश्वरः इति वक्तव्यं। परमेश्वरस्य कथम् आकाशपरिमाणतुल्यत्वं ज्यायान् आकाशात् इति श्रुत्यन्तरान् तद्विरोधो भवति खलु इति प्रश्नः। नैष दोषः। पुण्डरीकवेष्टनप्राप्तदहरत्वनिवृत्तिपरत्वाद् वाक्यस्य न तावत्त्वप्रतिपत्तिप्रतिपादनपरत्वं प्रतिपादनपरत्वं। कः अर्थः? परमेश्वरस्य परिमाणं किम् इति अपेक्षायां यावान् अयम् आकाशो वर्तते तावान् परमेश्वरः वर्तते इति प्रतिपादने तात्पर्यं न। पुण्डरीकायतनत्वकृतं परिच्छिन्नत्वं वारयितुम् उच्यते तावदेव। पुण्डरीकायतनत्वकृतं परिच्छिन्नपरिमाणवत्वं नास्ति इत्यत्रैव तात्पर्यम्। अस्य महाभूताकाशस्य यावत् परिमाणं तावत् अस्य अस्ति इति कथने तात्पर्यं नास्ति। पुण्डरीकवेष्टनप्राप्तदहरत्वनिवृत्तिपरत्वाद् वाक्यस्य पुण्डरीकवेष्टनप्राप्तं यद्दहरत्वम् अल्पपरिमाणकत्वं परमेश्वरे अल्पत्वम् अल्पपरिमाणवत्वं निवृत्तिरेव क्रियते। यावान् वा अयम् आकाशः इत्यनेन, न तु आकाशसजातीयपरिमाणवत्वविधाने अस्य वाक्यशेषस्य उद्देश्यं नास्ति। उभयप्रतिपादने हि वाक्यं भिद्येत न च उभयं प्रतिपाद्यते। तत्र आकाशपरिमाणवत्वं च प्रतिपाद्यते, परिच्छिन्नपरिमाणवत्वनिवृत्तिश्च प्रतिपाद्यते इति नापेक्षते। वाक्यं भिद्येत। न च कल्पितभेदे इदं किमर्थमुक्तं? वाक्यभेदः एवम् अर्थद्वयं वर्ण्यते। उभयत्र तात्पर्यमस्ति इत्युक्ते वाक्यभेदः इति। एकत्रैव तात्पर्यं। परिच्छिन्नपरिमाणवत्वं नास्ति इत्यत्रैव तात्पर्यम्। आकाशसजातीयपरिमाणवत्वम् अस्ति इत्यत्र तात्पर्यं नास्ति। उभयत्र तात्पर्ये वाक्यभेदः स्यात्।
न च कल्पितभेदे पुण्डरीकवेष्टितः आकाशैकदेशे द्यावा पुण्डरीकवेष्टिते वेष्टिते आकाशैकदेशे द्यावा पृथिव्यादीनाम् अन्तःसमाधानम् उपपद्यते। कल्पितभेदे पुण्डरीकवेष्टिते आकाश एकदेशे द्यावा पृथिव्यादीनाम् अन्तःसमाधानम् उपपद्यते। भेदकल्पना निवृत्तौ सत्यामेव उपपद्यते इति। द्यावा पृथिव्यादीनाम् अन्तःसमाहितत्वं वक्तव्यं खलु। उभे अस्मिन् द्यावा पृथिवी अन्तरेव समाहिते इति वचनस्य योजनाय द्यावा पृथिव्यादीनां समाधानं तत्र स्थितिः वक्तव्या। तच्च कल्पितभेदकृतं परिच्छिन्नत्वं कल्पितभेदे पुण्डरीकवेष्टिते आकाशैकदेशे इत्युक्ते पूर्वपक्षिणा उक्तरीत्या कल्पितभेदः आकाश एकदेशः खलु। तं कल्पितभेदम् आकाशं तथैव अवस्थाप्य तत्र द्यावापृथिव्यादीनाम् आश्रयत्वं निरूपयितुं न शक्यते। तर्हि भेदकल्पनां परित्यज्यैव तद्वक्तव्यम् इत्यायातम्। एष आत्मा अपहतपात्मा विजरो विमृत्युर्विशोको विजिघत्सो अपिपासः सत्यकामः सत्यसङ्कल्पः इति च आत्मत्व अपहतपात्मत्वादेश्च गुणाः न भूताकाशे सम्भवन्ति। इदं च हेत्वन्तरम्। एते गुणाः भूताकाशस्य न सम्भवन्ति। अपहतपात्मत्वं विजरत्वं विमृत्युत्वं विशोकत्वम् एते सर्वे कथं न सम्भवन्ति। सत्यकामत्वं सत्यसङ्कल्पत्वं मास्तु भूताकाशे। अपहतपाप्मत्वं भवति किल, विजरत्वं भवति किल, विमृत्युत्वं विशोकत्वं शोकशून्यत्वं मृत्युशून्यत्वं जडत्वात् प्रसक्तिरेव नास्ति खलु किमर्थं वक्तव्यम्। अत एव प्रसक्तिर्नास्ति इत्यर्थः। स्वरूपसम्बन्धेन एते अभावाः भवन्ति परन्तु यदा एते वर्तन्ते यदा पाप्मा नास्ति इति श्रुत्या विशिष्य उच्यते तदा प्रसक्तिर्वक्तव्या। तन्नास्ति इति कृत्वा अयं वाक्यशेषः भूताकाशे न घटते। यद्यप्यात्मशब्दः जीवे सम्भवति तथापि इतरेभ्यः कारणेभ्यो जीवशङ्कापि निवर्तिता भवति। जीवपरपूर्वपक्षः खण्डनीयः। न हि उपाधिपरिच्छिन्नस्य आराग्रोपमितस्य जीवस्य पुण्डरीकवेष्टनकृतं दहरत्वं शक्यं निवर्तयितुम्। जीवः अयं गृह्यते इत्युक्ते जीवस्य यावान् वा अयम् आकाशः तावान् एषः अन्तर्हृदये आकाशः इति तु योजयितुं न शक्यते। यदि योज्येत तर्हि किं भवति, हृदयपुण्डरीकवेष्टनकृतं दहरत्वं निवर्तेत जीवस्य। हृदयपुण्डरीकवेष्टनकृतं दहरत्वम् अल्पपरिमाणवत्वं जीवस्य निवर्तेत, तन्नैव निवर्तयितुं शक्यते। एवं परन्तु तदपेक्षया अधिकपरिमाणक उपाध्युपहितत्वमस्ति जीवस्य न वर्तते। जीवस्य स्वारसिकः अयम् उपाधिः हृदयपुण्डरीक आदिकं न स्थूलशरीरमपि उपाधिः खलु। स्थूलशरीरं रूपम् उपाधिम् आदाय प्रयोजनं नास्ति। यतः यावान् वा अयम् आकाशः तावान् इत्यपेक्षते। एकं परिच्छेदं परित्यज्य अन्यं परिच्छेदमानीय प्रयोजनं नास्ति। तर्हि किं कर्तव्यं, परिच्छेदं परित्यज्य सर्वं परिच्छेदं परित्यज्य इदं अयं वाक्यशेषः जीवे योजनीयः स्यात्। शक्यते न शक्यते इति न, परमात्मैक्यमादाय। तर्हि परमात्मैक्यमादाय एव इदं कर्तव्यं। तर्हि परमात्मा एव वर्ण्यते इति खलु आयातम्। परमात्मस्वरूपेण जीवस्यापि एवं वर्तते इत्युक्ते जीवस्य वास्तविकं परमात्मस्वरूपत्वम् आदाय यदि वर्णनीयं तर्हि परमात्मा एव अत्र प्रतिपाद्यते इति वर्ण्यते। न ह्युपाधिपरिच्छिन्नस्य आराग्रूपमितस्य जीवस्य पुण्डरीकवेष्टनकृतं दहरत्वं शक्यं निवर्तयितुं। जैवेन रूपेण स्थितिकाले परिच्छिन्नपरिमाणवत्वं तस्य आवश्यकं, तद् नैव निवर्तनीयं। तद् निवर्तितं चेत् जैवं रूपं नास्ति ततः परं। वस्तुगत्या तादृशं निवर्तयितुं शक्यते खलु इति चेत् तर्हि परमात्मा एव वस्तुतः निवर्तयितुं शक्यते। जीवस्य अल्पपरिमाणवत्वं नैव निवर्तते इति आशयो अभिप्रायो न। तद् निवर्तते चेत् तत्र जीवः प्रतिपाद्यते इति गतं तदेव। ब्रह्माभेदविवक्षया अन्यत्र आराग्रमात्रो ह्यवरोऽपि दृष्टः इति परमात्मा खलु उक्तः।
आत्मा उक्तः तावदेव आराग्रमात्रः अवरोऽपि दृष्टः इति जीवविषये एव इयं श्रुतिः आराग्रमात्रः इति तत्र अवरः इत्यस्य न वरः यस्मात् सः अवरः इत्युक्तम्। सत्यं सत्यं स्वरूपेण अवरः उपाधिना आराग्रमात्रः इत्यर्थः स्वरूपेण अवरः इत्यस्य अर्थः कः स्वरूपेण इत्युक्ते जैवेन रूपेण इत्यर्थो न उपाधिपरिच्छेदरहितरूपेण इत्यर्थः वास्तविकेन रूपेण अवरः इदानीं जीवः इति कश्चित् पूर्वपक्षं जीव एव अत्र उच्यते इति पूर्वपक्षवादिनाम् आशयकः जैवेन रूपेण जीवः उच्यते इति खलु अन्यथा पूर्वपक्षः एव न स्यात् सः जीवः परमात्मा च भवन्मते एक एव खलु इति न प्रष्टव्यम् इदानीं तदादाय अत्र विभागेन पूर्वपक्षः कर्तुं न शक्यते अयं परमात्मा न किन्तु जीवात्मा एव इति वदतः आशयः जैवेन रूपेण सः प्रतिष्ठापनीयः तदा एव पूर्वपक्षः सिद्ध्यति तर्हि उपाधिकृतं परिच्छिन्नपरिमाणवत्वं नैव निवर्तनीयं तद् निवर्तयितुं वाक्यशेषः आगच्छति कथं तर्हि जीवः अत्र गृह्यते इति सिद्धान्तिनाम् आशयः ब्रह्माभेदविवक्षया जीवस्य सर्वगतत्वादि विवक्ष्यते इति चेत् यदात्मतया जीवस्य सर्वगतत्वादि विवक्ष्येत तस्यैव ब्रह्मणः साक्षात् सर्वगतत्वादि विवक्ष्यताम् इति यदात्मतया वास्तविकं शास्त्रीयं ब्रह्मात्मैकत्वम् आदाय शास्त्रीयं ब्रह्मात्मैकत्वम् आदाय अहं यावान् वा अयम् आकाशः वाक्यशेषं योजयिष्यामि इति उच्यते चेत् तर्हि ब्रह्मैव उच्यताम् यदादाय अस्य सर्वात्मकत्वं किं सर्वाधारत्वं च योजनीयं तदेव अत्र प्रतिपाद्यते इत्युच्यताम् दहराकाशशब्देन प्रतिपाद्यते इत्युच्यताम् इति उक्तम् यदप्युक्तं ब्रह्मपुरमिति इदानीं पृच्छति तथा न पूर्वपक्षी वदति ब्रह्मपुरम् इति पदं वर्तते खलु तत्स्वारस्याय मया जीवः दहराकाशः इति उच्यते तर्हि तत्र वाक्यशेषः योजनीयः तथैव योजनीयः भवदीय खण्डनं समीचीनं नास्ति यदात्मतया जीवस्य सर्वगतत्वादि विवक्ष्येत तस्यैव ब्रह्मणः साक्षात् अत्र ग्रहणं क्रियताम् इति तथा न ब्रह्मणः साक्षात् अत्र ग्रहणं न क्रियते जीवस्यैव ग्रहणं क्रियते तस्य सर्वात्मकत्वं सर्वाधारत्वं च वास्तविकं वास्तविकीं ब्रह्मरूपताम् आदाय योज्यते च किमर्थं यत्नः क्रियते एतत् न सम्भवति इति न सम्भवति एवं योजयितुं शक्यते परन्तु यत्नः किमर्थं क्रियते इति वक्तव्यं ब्रह्मपुरम् इति पदस्वारस्याय इति वदेत् खलु सः तदानीं तत्र समाधानं दीयते यदप्युक्तं ब्रह्मपुरम् इति जीवेन परस्य उपलक्षितत्वाद् राज्ञ इव जीवस्य एव इदं पुरस्वामिनः पुरैकदेशवर्तित्वमस्तु इति यदप्युक्तम् इदमेव पूर्वपक्षिणा उक्तं पुनः पूर्वपक्षिणा यदुक्तं तद् अनूद्यते ब्रह्मपुरमिति अत्र ब्रूमः इत्यारभ्य खण्डनं यदप्युक्तं ब्रह्मपुरमिति जीवेन परस्य उपलक्षितत्वात् ब्रह्मशब्द जीवेन परस्य उपलक्षितत्वात् राज्ञ इव जीवस्य एव इदं पुरस्वामिनः पुरैकदेशवर्तित्वम् जीवेन परस्य उपलक्षितत्वात् तथा उक्तं वा ब्रह्मपुरमिति जीवेन परस्य उपलक्षितत्वात् राज्ञ इव जीवस्य इदं पुरस्वामिनः पुरैकदेशवर्तित्वमस्तु ब्रह्मपुरमिति पदेन जीवस्य गृहीतत्वात् पश्यामः अत्र ब्रूमः परस्येदं ब्रह्मणः पुरं परस्य राज्ञः उपलक्षितत्वात् इत्यन्वयः कर्तुं शक्यते तथा विवक्षा नास्ति भोः राज्ञः इति किमर्थं परस्य इति किमर्थं वक्तव्यं परस्य पुरम् इति यथा राज्ञः पुरं भवति तथा शरीरं पुरम् परस्य इति वा पुरस्य इति नास्ति खलु अस्ति परस्य उपलक्षितत्वात् परमात्मनः इति अर्थग्रहणे
योजनं न सम्भवति। अस्तु पश्यामः, समयः गच्छति। अत्र ब्रूमः तत् पूर्वपक्षिणा पूर्वं किमुक्तं ब्रह्मपुरम् इत्यत्र ब्रह्मशब्देन जीवः उच्यते। एवं तत् ब्रह्मणः पुरम् इत्युक्ते तत्स्वामिकं पुरम् इदं शरीरं स्वस्वामिभावसम्बन्धस्तु जीवस्यैव घटते, न तु परस्य। इदानीं पुरे एकदेशे अवस्थानमपि उपपादयितुं शक्यते। अत्र ब्रूमः परस्यैव इदं ब्रह्मणः पुरं सच्छरीरं ब्रह्मपुरम् इत्युच्यते ब्रह्मशब्दस्य तस्मिन् मुख्यत्वात्। परस्यैव इदं ब्रह्मणः पुरं सत् शरीरं ब्रह्मपुरमित्युच्यते इत्येव। कुतः? ब्रह्मशब्दस्य परमात्मनि मुख्यत्वात्। तस्याप्यस्ति पुरेण अनेन सम्बन्धः उपलब्ध्यधिष्ठानत्वात्। स एतस्मात् जीवघनात् परात्परं पुरुषयं पुरुषमीक्षते स वा अयं पुरुषः सर्वासु पुरुषु पुरुषयः इत्यादि श्रुतिभ्यः। पुरुषशब्दः पुरुषयः इत्यादि व्युत्पत्तिं प्रदर्श्य श्रुतिरेव स्वयं परमात्मनि स्थापयति। पुरुषयः सर्वासु पुरुषु पुरुषयः। अवगतं खलु? तथा च एतस्मात् जीवघनात् परात्परं पुरुषयं पुरुषमीक्षते इति वाक्यशेषो वर्तते अत्र। अत्रैव न, प्रश्नोपनिषदि अस्ति। एतस्मात् जीवघनात् परात्परं पुरुषयं पुरुषम्। इदं पुरुषशब्दः वर्तते इत्यत्र उदाहरणं तावदेव। पुरुषशब्दः ब्रह्मणि वर्तते। पुरुषशब्दः कथं ब्रह्मणि वर्तते इत्युक्ते श्रुतिरेव स्वयं प्रदर्शयति पुरुषयः इति। पुरं शरीरमेव। पूः पुरौ पुरः पुरि अथवा पुरे। पुरशब्देन वा पूः इति शब्देन वा शरीरम् उच्यते। तत्र परमात्मनः स्थितिर्वर्णिता वर्तते। नाम पुरेण सह परमात्मनः सम्बन्धमादाय एव पुरुषशब्दः प्रवर्तते। विशिष्य उपलब्धिस्थानम् इति अभिप्रायः अस्ति। एवञ्च कश्चित् सम्बन्धविशेषः शरीरेण सह अस्ति। सः स्वस्वामिभावसम्बन्धः एव अपेक्षते इति नास्ति। सम्बन्धविशेषः एव अस्ति। कः? तत्र विशिष्य अभिव्यक्तिः इति अयमेव विशेषः। इत्येतदादाय ब्रह्मशब्दस्य च ब्रह्मणि परमात्मनि प्रसिद्धिं च आदाय पश्यामश्चेत् ब्रह्मपुरम् इत्यपि शरीरस्य ग्रहणे परमात्मानमादाय अपि परमात्मनः पुरम् इत्यर्थेपि शरीरं ब्रह्मपुरम् इति वक्तुं शक्यते। अथवा जीवपुरे एव अस्मिन् ब्रह्म सन्निहितम् उपलक्ष्यते, यथा साळग्रामे विष्णुः सन्निहितः इति तद्वत्। अथवा इति प्रकारान्तरेण व्याख्यानं। ब्रह्मशब्दः भवदुक्तरीत्या जीव एव भवतु, भवदुक्तस्वारस्येनैव स्वीकुर्मः। ब्रह्मशब्देन जीव एव उच्यते। यतः जीवः खलु अत्र शरीरस्य स्वामी इति कृत्वा ब्रह्मपुरम् इति जीवपुरम् इत्यर्थे एव शरीरं स्वीक्रियते। जीवस्यैव पुरमिदं। जीवस्य एवञ्च ब्रह्मपुरम् इति शब्देन जीवपुरम् इत्यर्थो लब्धः। इत्युक्ते जीवपुरत्वेन रूपेण शरीरम् उपस्थापितं। ब्रह्मशब्दस्य जीवपरत्वे जीवपुरत्वेन रूपेण शरीरम् उपस्थापितं भवति। तथैव अस्तु। तथापि दहराकाशः इत्यनेन परमात्मनः परिग्रहे कोऽपि क्लेशो नास्ति। जीवपुरे अस्मिन् परमात्मा उपस्थितः इत्युक्तं भवति तावदेव। जीवपुरे जीवः खलु उपस्थितो भवति। अस्तु, जीवोऽपि उपस्थितः। जीवपुरे जीवः उपस्थितः इति विशिष्य न वक्तव्यम्। अन्यः कश्चन विशिष्य उपस्थितो वा अस्ति, परमात्मा उपस्थितः, सः खलु वक्तव्यः। इत्येतदर्थं दहराकाशः इति परमात्मा उच्यते इति स्वीक्रियताम् इति प्रकारान्तरेण व्याख्यानम्। अथवा जीवपुरे एव अस्मिन् ब्रह्म सन्निहितम् उपलक्ष्यते, यथा साळग्रामे विष्णुः सन्निहितः इति तद्वत्। एवं साळग्रामे यथा विष्णुः सन्निहितः इति उच्यते, तद्वत् जीवपुरे एव अस्मिन् शरीरे ब्रह्म सन्निहितं न भवितुमर्हति वा? भवति इत्येव। इदं तु षष्ठ्याः स्वस्वामिसम्बन्धार्थकत्वपक्षे, परन्तु स एव अर्थः इति नास्ति खलु। स्वस्वामिभावसम्बन्धः एव षष्ठ्याः कोऽपि सम्बन्धः विशिष्य अर्थो नास्ति। षष्ठ्यर्थः सम्बन्धसामान्यं तावदेव। सम्बन्धसामान्ये उपस्थिते सम्बन्धविशेषे पर्यवसानं कथं कर्तव्यम् इति आलोच्यते। तदानीं स्वत्वविशिष्टपदार्थस्य
स्वत्वविशिष्टवाचकपदसमभिव्याहारदशायां स्वस्वामिभावसम्बन्धः पुरस्फूर्तिकः इति न्यायः अस्ति। प्रकृते च शरीरं स्वत्वविशिष्टपदार्थः, तस्मात् अत्र शरीरवाचकपदं नास्ति वस्तुगत्या। शरीरवाचकपदं किमपि नास्ति। पुरशब्दः वर्तते, पुरशब्दो वर्तते तावदेव। पुरशब्दो वर्तते, शरीरं विवक्षितमिति ज्ञायते। शरीरं विवक्षितमिति ज्ञायते चेत् कस्य इदम् इति विवक्षायां यः अत्र स्वामी सः उपस्थितो भवति इति स्वस्वामिभावसम्बन्धः कथञ्चित् एवं कथञ्चित् पर्यवसानमित्येव। मनोमयप्राणशरीरः इत्यादौ तथा चिन्तितं, पूर्वपक्षिणा तथैव आलोचितं। मनः प्राणः इत्यादिकं जीवस्य खलु कार्यकरणरूपं भवति, तस्मात् करणकरणिभावसम्बन्धः पुरस्फूर्तिको भवति। एवमेव अत्र सम्बन्धसामान्ये षष्ठी, तत्र विशेषपर्यवसाने अयमेव विशेषपर्यवस्यति इति प्रतीयते, तदादाय उच्यते। इदमेव नियामकं, स्वत्ववाचकपदसंव्याहारः नियामकः। अत्र साक्षात् स्वत्ववाचकपदसमभिव्याहारोऽपि नास्ति, पुरशब्दः वर्तते। पुरशब्दः वर्तते। तद्यथेह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते लोकः क्षीयते इति च कर्मणाम् अन्तवत्फलत्वमुक्त्वा अथय इह आत्मानमनुविद्य व्रजन्त्येतांश्च सत्यकामान् कामांस्तेषां सर्वेषु लोकेषु कामचारो भवति इति प्रकृतदहराकाशविज्ञानस्य अनन्तफलत्वं वदन् परमात्मत्वम् अस्य सूचयति। पुनः युक्त्यन्तरम् इदं स्पष्टमस्ति। एवञ्च किं भवति इदानीं पुरशब्दमहिम्ना स्वस्वामिभावसम्बन्धः प्रतीयते, तर्हि जीव एव ब्रह्मशब्देन गृह्यते। ब्रह्मपुरम् इत्यनेन जीवपुरम् इत्येव लभ्यते। जीवपुरत्वेन रूपेण शरीरम् उपस्थाप्यते। तस्मिन् हृदयं पुण्डरीकं वेश्म भवति। तत्र दहराकाशः अस्ति इत्युक्ते सः दहराकाशः परमात्मा एव इति निर्णयो जातः। अन्ये च वाक्यशेषाः अत्र सङ्गच्छन्ते। तद्यथा इह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते इति अत्रैव वाक्यमिदम्। इति च कर्मणाम् अन्तवत्फलत्वमुक्त्वा किल, कर्मणाम् अन्तवत्फलत्वमुक्त्वा अनित्यफलत्वमुक्त्वा अथ य इह आत्मानम् अनुविद्य व्रजन्ति एतांश्च सत्यान् कामान् तेषां सर्वेषु लोकेषु कामचारो भवति। इत्युक्ते कर्मणाम् अनित्यफलत्वम् उक्त्वा तं मार्गं कर्ममार्गं परित्यज्य ये आत्मोपासनं प्रविशन्ति, ये इह आत्मानम् अनुविद्य ज्ञात्वा उपास्य आचार्योपदेशमनु ध्यानेन अनुभूय अस्तु साक्षात्कृत्य इह व्रजन्ति अनुविद्य व्रजन्ति एतांश्च सत्यान् कामान् तेषां सर्वेषु लोकेषु कामचारो भवति इति प्रकृतदहराकाशविज्ञानस्य अनन्तफलत्वं श्रूयते। प्रकृतदहराकाशविज्ञानम् अनन्तफलकम् इति श्रूयते। तर्हि परमात्मा दहराकाशस्य ज्ञेयस्य परमात्मत्वम् उपास्यं परमात्मा स्वरूपमेव उपास्यम् इति लभ्यते इति सूचयति। ज्ञानस्य अनन्तफलत्वोक्तेः एवं यदप्येतदुक्तं न दहराकाशस्य अन्वेष्टव्यत्वं विजिज्ञासितव्यत्वं च श्रुतं परविशेषणत्वेन उपादानात् इति अत्र ब्रूमः। यदप्येतदुक्तं दहराकाशस्य अन्वेष्टव्यत्वं विजिज्ञासितव्यत्वं च न श्रुतं किन्तु दहराकाशस्य न श्रुतं। दहराकाशम् उपस्थाप्य तस्मिन् यदन्तस्तदन्वेष्टव्यम् इति खलु उच्यते इति पृष्टं। कुतः परविशेषणत्वेन उपादानात् अन्यः कश्चन तत्र स्थितः वर्तते, तस्मिन् खलु अत्र एवं तस्य विशेषणं भवति दहराकाशः। दहराकाशे सः अन्यः स्थितः, सः विजिज्ञासितव्यः, एवं खलु उच्यते इति चेत् अत्र ब्रूमः। यद्यपि आकाशः न अन्वेष्टव्यत्वेन उक्तः स्यात् यावान् वा अयम् आकाशस्तावानेषोऽन्तर्हृदय आकाशः
इत्याकाशस्वरूपप्रदर्शनं न उपयुज्यते यद्याकाशः नान्वेष्टव्यत्वेन उक्तः स्यात् किं सिद्धान्तिना उच्यते अत्र दहराकाश एव अन्वेष्टव्यत्वेन उच्यते तस्य अन्तः विद्यमानः अन्वेष्टव्यत्वेन उच्यते इति न दहराकाश एव अत्र अन्वेष्टव्यत्वेन उच्यते यद्याकाशः न अन्वेष्टव्यत्वेन उक्तः स्यात् तर्हि यावान् वा अयम् आकाशः तावान् एषो अन्तर्हृदये आकाशः इत्यादि आकाशस्वरूपप्रदर्शनं नोपयुज्येत तस्य तस्मिन् यद् अन्तः तस्य खलु स्वरूपं प्रदर्शनीयम् इत्युक्ते दहराकाशः इति कश्चित् पदार्थः उपस्थापितः तस्मिन् अयम् आकाशः इति स एव अनुकृष्यते क्षणं दहराकाशः इति कश्चित् पदार्थः उपस्थापितः तस्य अन्तः अन्यः कश्चन वर्तते सः उपासितव्यः सः पदार्थस्तु दहराकाशो यदि न स्यात् तर्हि उपासितव्यश्च दहराकाशो न स्यात् स एव इति भवताम् अभिप्रायः तर्हि उपास्यस्य तस्य स्वरूपं प्रदर्शनीयं तदज्ञात्वा कथम् उपास्यते तर्हि इतः परं वाक्यशेषः कः यदर्थं किमर्थं प्रवर्तेत अवश्यम् उपास्य स्वरूपं प्रतिपादयितुमेव अन्यथा उपासितुं न शक्यते वाक्यशेषश्च किं करोति आकाशस्यैव स्वरूपं प्रतिपादयति यावान् वा अयम् आकाशः तावान् एषो अन्तर्हृदये आकाशः इति तर्हि आकाशस्यैव स्वरूपं पुनः पुनः प्रतिपादयति इति कृत्वा आकाशः आकाशः इत्येव पदं पुनः प्रयुज्यते तस्य अल्पपरिमाणनिवृत्त्यादिकम् आकाशस्य क्रियते किमर्थं तस्य यदि उपास्यत्वं न स्यात् तर्हि यस्य उपास्यत्वं तस्य खलु विशेषः वक्तव्यः तदनुक्त्वा आकाशस्यैव विशेषः उच्यते तस्मात् आकाशस्यैव उपास्यत्वं वक्तव्यम् इति स्थितम् एतदर्थं किं कर्तव्यं व्यवहितपरामर्शः कर्तव्यः इत्येव व्यवहितोपि परामर्ष्टव्यः तत्र अत्यन्तं विरोधोपि नास्ति व्यवहितपरामर्शस्वीकारे तच्छब्दः खलु वर्तते तस्मिन् यदन्तस्तदन्वेष्टव्यं तद्वाव विजिज्ञासितव्यम् इति तद्वाक्यं पश्यतु पुनः विषयवाक्यम् अथ यदिदम् अस्मिन् ब्रह्मपुरे दहरं पुण्डरीकं वेश्म दहरः अस्मिन् अन्तराकाशः सर्वत्र अस्मिन् इति इदं पदं वर्तते यदिदम् अस्मिन् ब्रह्मपुरे दहरं पुण्डरीकं वेश्म दहरः अस्मिन् अन्तराकाशः तस्मिन् इदं शब्दः तच्छब्दश्च यदा मिलित्वा प्रयुज्यते तदा इदं शब्देन सन्निहितपरामर्शः तच्छब्देन व्यवहितपरामर्शः एवं व्यवस्था कर्तुं शक्यते तच्छब्दस्तु उत्सर्गतः पूर्वप्रकृतं परामर्शति तावदेव पूर्वप्रकृतम् अव्यवहितं वा व्यवहितं वा स्यात् अव्यवहितस्य परामर्शेऽपि तच्छब्दः समर्थ एव असमर्थो न अव्यवहितपूर्वोपस्थितस्यापि परामर्शं कुर्यादेव परन्तु इदं शब्दं तच्छब्दं च मिलित्वा यदा यत्र व्यवहारः क्रियते तर्हि कश्चित् विशेषः तत्र तच्छब्दप्रयोगेण विवक्षितः इति लभ्यते एतद्बलात् अत्र तच्छब्देन व्यवहितपरामर्शः क्रियते इदं शब्देन सन्निहितपरामर्शः क्रियते इत्येवं व्यवस्थायां कोऽपि दोषो नास्ति तथा च तस्मिन् इत्यनेन तस्मिन् पुण्डरीके इत्यर्थः दहरं पुण्डरीकं वेश्म इति यदुक्तं तस्मिन् वेश्मनि इत्यर्थः गृह्यते तस्मिन् यदन्तः किमस्ति दहराकाशः पूर्वोक्तः दहराकाशः तद्वाव जिज्ञासितव्यम् इत्युक्ते दहराकाशस्यैव जिज्ञास्यत्वं व्यवस्थापयितुं शक्यते इति यद्याकाशः न अन्वेष्टव्यत्वेन उक्तः स्यात् यावान् वा अयम् आकाशः